ओम श्री गणेशाय नमः। श्री हनुमान अष्टोत्तर शतनाम स्तोत्रम्। आंजनेयो महावीरो हनुमान मारुतात्मजः। तत्वज्ञान प्रदः सीता देवी मुद्रा प्रदायकः। अशोकवनिकाच्छेद सर्वमाया विभञ्जनः। शरवन्द विमोक्ता च रक्षो विदुवंशकारकः। परविद्या परिहारः परशौर्य विनाशनः। परमंत्र निराकर्ता परयंत्र प्रभेदकः। सर्वग्रह विनाशी च भीमसेन सहायकृत। सर्वदुःखहरः सर्व लोकचारी मनोजवः। पारिजातद्रुमूलस्था सर्वमंत्रस्वरूपवान्। सर्वतंत्रस्वरूपी च सर्वयंत्रात्मकस्तथा। कपीश्वरो महाकायः सर्वरोगहरः प्रभु। बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः। कपिसेनानायकश्च भविष्यच्चतुराननः। कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान्। संचलद्वाल सन्नद्ध लम्बमान शिखोज्ज्वलः। गंधर्व विद्या तत्त्वज्ञो महाबल पराक्रमः। कारागृह विमुक्ता च श्रृंखला बंध मोचकः। सागरोत्तारकः प्राज्ञो रामदूता प्रतापवान्। वानरः केसरी सुतः सीता शोक निवारकः। अंजना गर्भ संभूतो वालार्क सदृशाननः। विभीषण प्रिय करो दस ग्रीव कुलांतकः। लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः। चिरंजीवी राम भक्तो दैत्यकार्य विघातकः। अक्षयहंता कांचनाभः पंचवक्त्रो महातपाः। लंकिणी भंजना श्रीमान सिंहिका प्राण भंजनः। गंधमादन शैलस्थो लंकापुर विदाहकः। सुग्रीव सचिवो धीरः शूरो दैत्य कुलांतकः। सुरार्चितो महातेजा रामचूड़ामणि प्रदः। कामरूपी पिंगलाक्षो वार्धिमयी नाकपूजितः। कवली कृतमार्तांड मंडलो विजितेन्द्रियः। राम सुग्रीव संधाता वही रावण मर्दना। स्फटिका भोवागधीशो नव्याकृति पंडितः। चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः। संजीवन गाहर्ता शुचिर्वाग्मी दृढव्रता। कालनेमि प्रमथनो हरिमर्कट मर्कटकः। दान्ता शान्ता प्रसन्नात्मा शतकंठ मदापहृत। योगी राम कथालोलः सीतान्वेषण पंडितः। वज्रदंष्टो वज्रनखो रुद्रवीर्य समुद्भवः। इंद्रजित् प्रहितामोघा ब्रह्मास्त्र विनिवारकः। पार्थध्वजाग्र संवासी सरपंजर भेदकः। दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धनः। सीता समेत श्रीराम पादसेवा धुरंधरा। इत्येवं श्री हनुमतो नाम्नाम् अष्टोत्तरं शतं। या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्री हनुमद्देवार्पणमस्तु। आंजनेयो महावीरो हनुमान मारुतात्मजः। तत्वज्ञान प्रदः सीता देवी मुद्रा प्रदायकः। अशोकवनिकाच्छेद सर्वमाया विभञ्जनः। शरवन्द विमोक्ता च रक्षो विदुवंशकारकः। परविद्या परिहारः परशौर्य विनाशनः। परमंत्र निराकर्ता परयंत्र प्रभेदकः। सर्वग्रह विनाशी च भीमसेन सहायकृत। सर्वदुःखहरः सर्व लोकचारी मनोजवः। पारिजातद्रुमूलस्था सर्वमंत्रस्वरूपवान्।
सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धः लम्ब्यमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मिदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेद सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धः लम्ब्यमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः
विभीषण प्रिय करो 10 ग्रीव कुलांतकः लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्यकार्य विघातकः अक्षयहंता कांचनाभः पंचवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राण भंजनः गंधमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः राम सुग्रीव संधाता महि रावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मिदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहितामोघा ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्र संवासी सरपंजरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धना सीता समेत श्रीराम पादसेवा धुरंधरा इत्येवं श्री हनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्री हनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाक्षेत सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्या परिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयंत्र प्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् संचलद्वालसन्नद्ध लम्बमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो 10 ग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहंता कांचनाभः पंचवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राण भंजनः गंधमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः राम सुग्रीव संधाता
वहीं रावणमर्दना स्फटिका भोवागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मिदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहिता मोघा ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्र संवासी सरपंजर भेदकः दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धना सीता समेत श्रीराम पादसेवा धुरंधरा इत्येवं श्री हनुमतो नाम्नाम् अष्टोत्तरं शतं या पठे शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्री हनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्या परिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयंत्र प्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्तस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धः लम्ब्यमानसखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूता प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादन शैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता वहीं रावणमर्दना स्फटिका भोवागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मिदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहिता मोघा ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्र संवासी सरपंजर भेदकः दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धना
सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेद सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वारसन्नद्धः लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मीदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेद सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता
परयंत्र प्रभेदकः सर्वग्रह विनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्व लोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्तस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् संचलद्वाल सन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृह विमुक्ता च श्रृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूता प्रतापवान् वानरः केसरी सुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राणभंजनः गन्धमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीव सन्धाता वहि रावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मीदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्य समुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्र विनिवारका पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धना सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेद सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्व लोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्तस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् संचलद्वाल सन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः
कारागृह विमुक्ता च श्रृंखलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूता प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राणभंजनः गन्धमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मिदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेद सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विरवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धः लम्ब्यमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च श्रृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूता प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राणभंजनः गन्धमादन शैलस्थो
लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मीदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेद सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्तस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मीदृणव्रता
कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहितामोघा ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्रसंवासी सरपंजरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धना सीता समेत श्रीराम पादसेवा धुरंधरा इत्येवं श्री हनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्री हनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेद सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् संचलद्वालसन्नद्ध लम्बमानसिकोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राणभंजनः गन्धमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मीदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहितामोघा ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्रसंवासी सरपंजरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धना सीता समेत श्रीराम पादसेवा धुरंधरा इत्येवं श्री हनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्।
श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेद सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्तस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धः लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिकाप्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महिरावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मिदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सर्पञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं य पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेद सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्तस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा
कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धः लम्ब्यमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महि रावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मिदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहिता मोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवाधुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभु बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धः लम्ब्यमानशिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो वालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः
लक्ष्मण प्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी राम भक्तो दैत्यकार्य विघातकः अक्षहंता कांचनाभः पंचवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राण भंजनः गंधमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः राम सुग्रीव संधाता महिरावणमर्दना स्फटिकाभो वागधीशो नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मिदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्य समुद्भवः इंद्रजित् प्रहितामोघा ब्रह्मास्त्र विनिवारकः पार्थध्वजाग्र संवासी सरपंजरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धना सीता समेत श्रीराम पादसेवा धुरंधरा इत्येवं श्री हनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्री हनुमद्देवार्पणमस्तु। आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्रा प्रदायकः अशोकवनिकाच्छेत सर्वमाया विभञ्जनः सर्वबन्धविमोक्ता च रक्षो विदुवंशकारकः परविद्या परिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयंत्र प्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्था सर्वमन्तस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमार ब्रह्मचारी च रत्नकुण्डलदीप्तिमान् संचलद्वालसन्नद्ध लम्बमानसिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः कारागृहविमुक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरीसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरंजीवी रामभक्तो दैत्यकार्यविघातकः अक्षहंता कांचनाभः पंचवक्त्रो महातपाः लंकिणी भंजनः श्रीमान् सिंहिका प्राण भंजनः गंधमादन शैलस्थो लंकापुरविदाहकः सुग्रीव सचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिंगलाक्षो वार्धिमयी नाकपूजितः कवलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः राम सुग्रीव संधाता महिरावणमर्दना स्फटिकाभो वागधीशो
नव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवन गाहर्ता शुचिर्वाग्मिदृणव्रता कालनेमि प्रमथनो हरिमर्कटमर्कटकः दान्ता शान्ता प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषण पंडितः वज्रदंष्टो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघा ब्रह्मास्त्रविनिवारकः पार्थध्वजाग्रसंवासी सरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीता समेत श्रीराम पादसेवा धुरन्धरा इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं या पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमद्देवार्पणमस्तु।